ॐ श्री परमात्मने नमः। अथ पञ्चमोऽध्यायः। अर्जुन उवाच, संन्यासं कर्मणां कृष्ण, पुनर्योगञ्च शंससि, यच्छ्रेययेतयोरेकं तन्मे ब्रूहि सुनिश्चितम्। श्रीभगवानुवाच, संन्यासकर्मयोगश्च निःश्रेयसकराभुभौ, तयोस्तु कर्मसन्न्यासात् कर्मयोगो विशिष्यते। ज्ञेयस्स नित्यसन्न्यासी यो न द्वेष्टि न काङ्क्षति, निर्द्वन्द्वो हि महाबाहो, सुखं बन्धात् प्रमुच्यते। साङ्ख्ययोगौ पृथक् बाला प्रवदन्ति न पण्डितः, एकमप्यास्थितः सम्य उभयोर्विन्दते फलम्। यत्साङ्ख्यप्राप्यते स्थानं तद्योगैरपि गम्यति, एकं साङ्ख्यञ्च योगञ्च यः पश्यति स पश्यति। संन्यासस्तु महाबाहो दुःखमाप्तुमयो गतः, योगयुक्तो मुनिर्ब्रह्म न चिरेणाधिगच्छति। योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः, सर्वभूतात्मभूतात्मा कुर्वन्नपि न लिप्यते, नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववित्। पश्यै शृण्वन् स्पृशै जिघ्रन्, पश्यै शृण्वन् स्पृशै जिघ्रन्, नश्नन् गच्छन् स्वपैश्वसन्, नश्नन् गच्छन् स्वपैश्वसन्, प्रलपन् विसृजन् गृह्णन्, प्रलपन् विसृजन् गृह्णन्, नुन्मिषन् निमिषन्नपि, नुन्मिषन् निमिषन्नपि। इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति धारयन्, ब्रह्मण्याधाय कर्माणि सङ्गं त्यक्त्वा करोति यः, लिप्यते न स पापेन पद्मपत्रमिवाम्भसा, कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि। योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वा
कृत्वात्मशुद्धये युक्तकर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकी। अयुक्तकामकारेण फले सक्तो निबध्यते। सर्वकर्माणि मनसा सन्न्यस्यास्ते सुखं वशी। नवद्वारे पुरे देहि नैव कुर्वन्न कारयन्। न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः। न कर्मफलसंयोगं स्वभावस्तु प्रवर्तते। नादत्ते कस्यचित् पापं न चैव सुकृतं विभुः। अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः। ज्ञानेन तु तदज्ञानं येषां नाशितमात्मनः। तेषामादित्यवज्ञानं प्रकाशयति तत्परम्। तद्बुद्धयस्तदात्मानस् तन्निष्ठास्तत्परायणः। गच्छन्त्य पुनरावृत्तिं ज्ञाननिर्धूतकल्मषः। विद्याविनयसम्पन्ने ब्राह्मणे गविहस्तिनि। शुनिश्चैवश्वपाके च पण्डिताः समदर्शिनः। इहैव तैरर्जितः सर्वो येषां साम्ये स्थितं मनः। निर्दोषं हि समं ब्रह्म तस्माद् ब्रह्मणि ते स्थितः। न प्रहृष्यत् प्रियं प्राप्य न प्रहृष्यत् प्रियं प्राप्य नो द्विजेत् प्राप्य चाप्रियम्। नो द्विजेत् प्राप्य चाप्रियम्। स्थिरबुद्धिरसं मूढो ब्रह्मविद् ब्रह्मणि स्थितः। बाह्यस्पर्शेष्वसक्तात्मा विन्दत्यात्मनि यत्सुखम्। स ब्रह्मयोगयुक्तात्मा सुखमक्षयमश्नुते। एहि संस्पर्शजा भोगा दुःखयोनय एव ते। अद्यन्तवन्तः कौन्तेय न तेषु रमते बुधः। शक्नोति हैव यः सोढुम् प्राक् शरीरविमोक्षणात्। कामक्रोधोद्भवं वेगं स युक्तः स सुखी नरः। योऽन्तः सुखोऽन्तः
सुखोन्तरारामस् तथान्तर्ज्योतिरेवयः स योगी ब्रह्म निर्माणं ब्रह्मभूतोऽधिगच्छति लभन्ते ब्रह्म निर्माण मृषयक्षीणकल्मषः छिन्नद्वैधायतात्मनः सर्वभूतहिते रतः कामक्रोधवियुक्तानां यतीनां यतचेतसाम् अभित ब्रह्म निर्माणं वर्तते विदितात्मनाम् स्पर्शान् कृत्वा बहिर्बाह्याश् स्पर्शान् कृत्वा बहिर्बाह्याश् चक्षुश्चैवान्तरे भ्रुवोः चक्षुश्चैवान्तरे भ्रुवोः प्राणापानौ समौ कृत्वा नासाभ्यन्तरचारिणौ यतेन्द्रियमनोबुद्धिर्मुनिर्मोक्षपरायणः विगतेच्छाभयक्रोधो यः सदा मुक्त एव सः भोक्तारं यज्ञतपसाम् सर्वलोकमहेश्वरम् सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति ज्ञात्वा मां शान्तिमृच्छति ॐ तत्सदिति श्रीमद् भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मसन्न्यासयोगो नाम पञ्चमोऽध्यायः।